शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिर्विद्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम्। ଶ୍ରୀ ଅଷ୍ଟୋତ୍ତର ଶତନାମ। ଆସନ୍ତୁ ଶ୍ରବଣ କରିବା ଶ୍ରୀ ବିଷ୍ଣୁ ଅଷ୍ଟୋତ୍ତର ଶତନାମାବଳୀ। ବିଷ୍ଣୁ ଅଷ୍ଟୋତ୍ତର ଶତନାମାବଳୀ ଆନ୍ତରିକ ସହିତ ପାଠ କରୁଥିବା ଭକ୍ତମାନଙ୍କ ପାଇଁ ଅନେକ ଲାଭଦାୟକ। ଭଗବାନ ବିଷ୍ଣୁ ପାଦରେ ଏହା ଏକ ଭକ୍ତି ଭାବନା ଏବଂ ଆତ୍ମସମର୍ପଣ କରିବାର ଏକ ଉପାୟ। ଆତ୍ମସମର୍ପଣର ପ୍ରକୃତି ଜଣଙ୍କର ଅହଙ୍କାର ଏବଂ ଆତ୍ମଗର୍ବକୁ ନିୟନ୍ତ୍ରଣ କରେ। ଏହା ଜୀବନରେ ନକାରାତ୍ମକ ଶକ୍ତି ଏବଂ ମନ୍ଦ ଶକ୍ତିରୁ ରକ୍ଷା କରିବାରେ ସାହାଯ୍ୟ କରେ। ଆମେ ନିୟମିତ ଜପ କରି ଭଗବାନ ବିଷ୍ଣୁଙ୍କ ଈଶ୍ୱରୀୟ ଉପସ୍ଥିତି ଏବଂ ସୁରକ୍ଷା ଅନୁଭବ କରିପାରିବା। ଭଗବାନ ବିଷ୍ଣୁଙ୍କର ବିଭିନ୍ନ ନାମ ବର୍ଣ୍ଣନା କରୁଥିବା 108 ଈଶ୍ୱରୀୟ ନାମର ଏକ ତାଲିକାକୁ ନେଇ ବିଷ୍ଣୁ ଅଷ୍ଟୋତ୍ତର ଶତନାମାବଳୀ ଏକ ପବିତ୍ର ସ୍ତୋତ୍ର। ପ୍ରତ୍ୟେକ ନାମ ତାଙ୍କର ଈଶ୍ୱରୀୟ ପ୍ରକୃତି, ତାଙ୍କର ବିଭିନ୍ନ ଅବତାର ଏବଂ ବ୍ରହ୍ମାଣ୍ଡର ସଂରକ୍ଷଣକାରୀ ଭାବରେ ତାଙ୍କର ଭୂମିକାକୁ ଆଲୋକିତ କରେ। ଅଷ୍ଟୋତ୍ତର ଶତନାମାବଳୀ ଶବ୍ଦର ଅର୍ଥ ହେଉଛି 108 ନାମର ତାଲିକା। 108 ହିନ୍ଦୁ ଧର୍ମରେ ଏକ ପବିତ୍ର ସଂଖ୍ୟା ଭାବେ ବିବେଚନା କରାଯାଏ। ଭଗବାନ ବିଷ୍ଣୁଙ୍କ ସହ ଜଡ଼ିତ ବିଭିନ୍ନ ପ୍ରାଚୀନ ଶାସ୍ତ୍ର ବିଷ୍ଣୁ ଅଷ୍ଟୋତ୍ତର ଶତନାମାବଳୀରୁ ନିଆଯାଇଥିବାରୁ ଜଣାପଡ଼ିଛି। ତାଲିକାର ପ୍ରତ୍ୟେକ ନାମ ବିଷ୍ଣୁ ସହିତ ଜଡ଼ିତ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ଗୁଣ ଏବଂ ଗଭୀର ଅର୍ଥ ବହନ କରେ। ଭକ୍ତି ସହିତ ଏହି ନାମଗୁଡ଼ିକ ଜପ କରି ଭକ୍ତମାନେ ବିଷ୍ଣୁଙ୍କ ଈଶ୍ୱରୀୟ ଶକ୍ତି ସହିତ ସଂଯୁକ୍ତ ହେବେ। ଭଗବାନ ବିଷ୍ଣୁ ହିନ୍ଦୁ ଧର୍ମରେ ଏକ ପ୍ରମୁଖ ଦେବତା ଅଟନ୍ତି ଏବଂ ଏହାକୁ ବ୍ରହ୍ମାଣ୍ଡର ରକ୍ଷକ ବ୍ରାହ୍ମଣ ଭାବରେ ବିବେଚନା କରାଯାଏ। ବ୍ରହ୍ମାଣ୍ଡର ସନ୍ତୁଳନ ବଜାୟ ରଖିବା ଦାୟିତ୍ୱ ସହିତ ସେ ହେଉଛନ୍ତି ଭଗବାନ। ଯଦା ଯଦା ହି ଧର୍ମସ୍ୟ ଗ୍ଲାନିର୍ଭବତି ଭାରତ ଅଭ୍ୟୁତ୍ଥାନମଧର୍ମସ୍ୟ ତଦାତ୍ମାନଂ ସୃଜାମ୍ୟହम्। ପରିତ୍ରାଣାୟ ସାଧୂନାं ବିନାଶାୟ ଚ ଦୁଷ୍କୃତାಂ ଧର୍ମ ସଂସ୍ଥାପନାର୍ଥାୟ ସମ୍ଭବାମି ଯୁଗେ ଯୁଗେ। ଯେତେବେଳେ ଧର୍ମ କିମ୍ବା ଧାର୍ମିକତା ହ୍ରାସ ହୁଏ, ଭଗବାନ ବିଷ୍ଣୁ ପୃଥିବୀରେ ବିଭିନ୍ନ ରୂପରେ ଅବତାର କରନ୍ତି ଏବଂ ବ୍ରହ୍ମାଣ୍ଡକୁ ସୁରକ୍ଷା ଦିଅନ୍ତି। ବିଷ୍ଣୁଙ୍କ ତାଙ୍କ ଭକ୍ତମାନେ ସର୍ବୋପରି ଦେବତା ଭାବେ ବିବେଚନା କରନ୍ତି। ବ୍ରହ୍ମା ସୃଷ୍ଟିକର୍ତ୍ତା, ବିଷ୍ଣୁ ସଂରକ୍ଷଣକାରୀ ଏବଂ ଶିବ ବିନାଶ ଏକ ତ୍ରିମୂର୍ତ୍ତି ତ୍ରିଶକ୍ତି କୁହାଯାଏ। ସେମାନେ ଯଥାକ୍ରମେ ସୃଷ୍ଟି, ସୁରକ୍ଷା ଏବଂ ବିଲୋପ ପାଇଁ ଦାୟୀ। ଶ୍ରୀମନ୍ନାରାୟଣ, ଶ୍ରୀମନ୍ନାରାୟଣ, ଶ୍ରୀମନ୍ନାରାୟଣ। ଆସନ୍ତୁ ଶ୍ରବଣ କରିବା ବିଷ୍ଣୁ ଅଷ୍ଟୋତ୍ତର ଶତନାମ। ॐ विष्णवे नमः। ॐ केशवाय नमः। ॐ केशिशत्रवे नमः। ॐ सनातनाय नमः। ॐ कंसाराय नमः। ॐ धेनुकाराय नमः। ॐ शिशुपालरिपवे नमः। ॐ प्रभुवे नमः। ॐ यशोदानन्दनाय नमः। ॐ शौरये नमः। ॐ पुण्डरीकनिभीक्षणाय नमः। ॐ दामोदराय नमः। ॐ जगन्नाथाय नमः। ॐ जगत्कर्ते नमः। ॐ जगत्प्रियाय नमः। ॐ नारायणाय नमः। ॐ बलिध्वंसिने नमः। ॐ वामनाय नमः। ॐ। अदितिनन्दनाय नमः। ॐ कृष्णाय नमः। ॐ यदुकुलश्रेष्ठाय नमः। ॐ वासुदेवाय नमः। ॐ वसुप्रदाय नमः। ॐ अनन्ताय नमः। ॐ कैटभारये नमः। ॐ मल्लजिते नमः। ॐ नरकान्तकाय नमः। ॐ अच्युताय नमः। ॐ श्रीधराय नमः। ॐ श्रीमते नमः। ॐ श्रीपतये नमः। ॐ पुरुषोत्तमाय नमः। ॐ गोविन्दाय नमः। ॐ वनमालिने नमः। ॐ हृषीकेशाय नमः। ॐ अखिलात्रिघ्ने नमः। ॐ नृसिंहाय नमः। ॐ दैत्यशत्रवे नमः। ॐ मत्स्यदेवाय नमः। ॐ जगन्मयाय नमः। ॐ भूमिधारिणे नमः। ॐ महाकूर्माय नमः। ॐ वराहाय नमः। ॐ पृथिवीपतये नमः। ॐ वैकुण्ठाय नमः। ॐ पीतवाससे नमः। ॐ चक्रपाणाय नमः। ॐ गदाधराय नमः। ॐ शङ्खभूते नमः। ॐ पद्मपाणाय नमः। ॐ नन्दकिने नमः। ॐ गरुडध्वजाय नमः। ॐ चतुर्भुजाय नमः। ॐ महासत्त्वाय नमः। ॐ महाबुद्धये नमः। ॐ महाभुजाय नमः। ॐ महातेजसे नमः। ॐ महाबाहुप्रियाय नमः। ॐ महोत्सवाय नमः। ॐ प्रभवे नमः। ॐ विश्वक्षेणाय नमः। ॐ शार्ङ्गिणे नमः। ॐ पद्मनाभाय नमः। ॐ जनार्दनाय नमः। ॐ तुलसीवल्लभाय नमः। ॐ अपराय नमः। ॐ परेशाय नमः। ॐ परमेश्वराय नमः। ॐ परमक्लेशहारिणे नमः। ॐ परत्रसुखदाय नमः। ॐ परस्मै नमः। ॐ हृदयस्थाय नमः। ॐ अवरस्ताय नमः। ॐ अयाय नमः। ॐ मोहोदाय नमः। ॐ मोहनाशनाय नमः। ॐ समस्तपातकध्वंसिने नमः। ॐ महाबलबलान्तकाय नमः। ॐ रुक्मिणीरमणाय नमः। ॐ रुक्मिप्रतिज्ञाखण्डनाय नमः। ॐ महते नमः। ॐ दामबद्धाय नमः। ॐ क्लेशहारिणे नमः। ॐ गोवर्धनधराय नमः। ॐ हरये नमः। ॐ पूतनारये नमः। ॐ मुष्टिकारये नमः। ॐ यमलार्जुनभञ्जनाय नमः। ॐ उपेन्द्राय नमः। ॐ विश्वमूर्तये नमः। ॐ व्योमपादाय नमः। ॐ सनातनाय नमः। ॐ परमात्मने नमः। ॐ परब्रह्मणे नमः। ॐ प्रणतार्तिविनाशनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ महामायाय नमः। ॐ योगविदे नमः। ॐ विष्टरसवसे नमः। ॐ श्रीनिधये नमः। ॐ श्रीनिवासाय नमः। ॐ यज्ञभोक्त्रे नमः। ॐ सुखप्रदाय नमः। ॐ यज्ञेश्वराय नमः। ॐ रावणारये नमः। ॐ प्रलम्बघ्नाय नमः। ॐ अक्षाय नमः। ॐ अव्ययाय नमः। ॐ विष्णवे नमः। ॐ केशवाय नमः। ॐ केशिशत्रवे नमः। ॐ सनातनाय नमः। ॐ कंसारये नमः। ॐ धेनुकारये नमः। ॐ शिशुपालरिवे नमः। ॐ प्रभुवे नमः। ॐ यशोदानन्दनाय नमः। ॐ शौरये नमः। ॐ पुण्डरीकनिभीक्षणाय नमः। ॐ दामोदराय नमः। ॐ जगन्नाथाय नमः। ॐ जगत्कर्ते नमः। ॐ जगत्प्रियाय नमः। ॐ नारायणाय नमः। ॐ बलिध्वंसिने नमः। ॐ वामनाय नमः। ॐ अदितिनन्दनाय नमः। ॐ कृष्णाय नमः। ॐ यदुकुलश्रेष्ठाय नमः। ॐ वासुदेवाय नमः। ॐ वसुप्रदाय नमः। ॐ अनन्ताय नमः। ॐ कैटभारये नमः। ॐ मल्लजीते नमः। ॐ नरकान्तकाय नमः। ॐ अच्युताय नमः। ॐ श्रीधराय नमः। ॐ श्रीमते नमः। ॐ श्रीपतये नमः। ॐ पुरुषोत्तमाय नमः। ॐ गोविन्दाय नमः। ॐ वनमालिने नमः। ॐ हृषीकेशाय नमः। ॐ अखिलात्रिघ्ने नमः। ॐ। ॐ नृसिंहाय नमः। ॐ दैत्यशत्रवे नमः। ॐ मत्स्यदेवाय नमः। ॐ जगन्याय नमः। ॐ भूमिधारिणे नमः। ॐ महाकूर्माय नमः। ॐ वराहाय नमः। ॐ पृथिवीपतये नमः। ॐ वैकुण्ठाय नमः। ॐ पीतवाससे नमः। ॐ चक्रपाणये नमः। ॐ गदाधराय नमः। ॐ शङ्खभृते नमः। ॐ पद्मपाणये नमः। ॐ नन्दकिने नमः। ॐ गरुडध्वजाय नमः। ॐ चतुर्भुजाय नमः। ॐ महासत्त्वाय नमः। ॐ महाबुद्धये नमः। ॐ महाभुजाय नमः। ॐ महातेजसे नमः। ॐ महाबाहुप्रियाय नमः। ॐ महाशवाय नमः। ॐ प्रभुवे नमः। ॐ विश्वक्षणाय नमः। ॐ सार्घिणे नमः। ॐ पद्मनाभाय नमः। ॐ जनार्दनाय नमः। ॐ तुलसीवल्लभाय नमः। ॐ अपराय नमः। ॐ परेशाय नमः। ॐ परमेश्वराय नमः। ॐ परमक्लेशहारिणे नमः। ॐ परत्र सुखदाय नमः। ॐ परस्मै नमः। ॐ हृदयस्थाय नमः। ॐ अम्बरस्थाय नमः। ॐ अयाय नमः। ॐ महोदाय नमः। ॐ मोहनाशनाय नमः। ॐ समस्तपातकध्वंसिने नमः। ॐ महाबलबलान्तकाय नमः। ॐ रुक्मिणीरमणाय नमः। ॐ रुक्मिप्रतिज्ञाखण्डनाय नमः। ॐ महते नमः। ॐ दामबद्धाय नमः। ॐ क्लेशहारिणे नमः। ॐ गोवर्धनधराय नमः। ॐ हरये नमः। ॐ पूतनारये नमः। ॐ मुष्टिकारये नमः। ॐ यमलार्जुनभञ्जनाय नमः। ॐ उपेन्द्राय नमः। ॐ विश्वमूर्तये नमः। ॐ व्योमपादाय नमः। ॐ सनातनाय नमः। ॐ परमात्मने नमः। ॐ परब्रह्मणे नमः। ॐ प्रणतार्तिविनाशनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ महामायाय नमः। ॐ योगविदे नमः। ॐ विष्टरस्रवसे नमः। ॐ श्रीनिधये नमः। ॐ श्रीनिवासाय नमः। ॐ यज्ञभक्त्रे नमः। ॐ सुखप्रदाय नमः। ॐ यज्ञेश्वराय नमः। ॐ रावणारये नमः। ॐ प्रलम्बध्नाय नमः। ॐ अक्षयाय नमः। ॐ अव्ययाय नमः। इति श्रीविष्णु अष्टोत्तरशतनामावली सम्पूर्णम्। ଏହି ଅଷ୍ଟୋତ୍ତର ଶତନାମାବଳୀ ଦୁଇଥର ଗାନ କରାଯାଇଛି। ଆପଣମାନେ ଶ୍ରବଣ କରନ୍ତୁ ଏବଂ ବିଷ୍ଣୁଙ୍କ କୃପା ଲାଭ କରନ୍ତୁ। ଜୟ ଜଗନ୍ନାଥ, ଜୟ ଶିବଶମ୍ଭୋ।